इदानीम् उपस्थापनं करोमि। भवद्भिः ह्यः श्रुतं कारकप्रकरणस्य व्याख्याने शेखरोक्तदिशा यत् कर्तुः ईप्सितमं कर्म इत्यस्मिन् सूत्रे कर्तृग्रहणं किं मासेषु अश्वं बध्नाति, ईप्सितमं ग्रहणं किं पैसाउदनं भुङ्क्ते, तत्रापि तमपग्रहणं किम् अग्नेः माळवकं वारयति इति एते विचाराः मया तत्र कल्पिताः उपस्थापिताः। सम्प्रति शेखरकार्येण तमपग्रहणस्य प्रयोजन निरूपणा प्रसंगे ये आक्षेपाः अत्र उपस्थापिताः, ये विचाराः तैः अत्र गृहीताः, तान् सर्वान् विचारान् आक्षेपान् अहं यथाक्रमम् उपस्थापयामि। सावधानेन सर्वेपि भवन्तः विद्वांसः शृण्वन्तु इति मे कामना। तर्हि शेखरकारः यत् पूर्वमुक्तमासीत्, शेखरकार्येण यत् पूर्वमुक्तमासीत् अग्नेः माळवकं वारयति तदभावे तमप्रत्ययाभावे वारणार्थानामीप्सिता इति सूत्रम् अपवादः स्यात्। एवञ्च माळवकस्य कर्मत्वं न स्यात् एतावत् पर्यन्तं मया व्याख्यातम्। पुनः अहं कथयामि शेखरवाक्यं तमस्य फलन्तु इत्येतदारभ्य तमस्य फलन्तु तमप्रत्ययस्य फलन्तु अग्नेः माळवकं वारयति इति तदभावे तमपग्रहणाभावे वारणार्थानामीप्सितः इति अपवादः स्यात्। एवञ्च माळवकस्य कर्मत्वं न स्यात् अपितु अपादानत्वं स्यात्, अग्नेः माळवकात् वारयति इति वाक्यं स्यात्। एतावत् पर्यन्तं मया व्याख्यातम्। किन्तु नागेशभट्टः अग्रे सन्दिहानो भवति। नागेशभट्टः अग्रे प्रश्नम् उपस्थापयति न च इति शब्देन। शेखरः द्रष्टव्यः न च इति ग्रन्थेन। सः कथयति न च अग्नौ तच्चरितार्थं, न च अग्नौ तच्चरितार्थम् इति प्रश्नः नागेशेन क्रियते। मनसि कस्मिन् विषये एतावान् प्रश्नः आगतः? अपवाद विषये। अपवाद विषये नागेशः प्रश्नं कर्तुमिच्छति। सः कथयति कर्तुरीप्सितमं कर्मिति सामान्यं सूत्रं, वारणार्थानामीप्सितः इदं सूत्रं विशेषभूतं सूत्रम्, अतएव अपवादसूत्रं। तर्हि एतस्य अपवादत्वं कथं सम्भवति? यतोहि निरवकाशत्वम् अत्र नास्ति। वारणार्थानामीप्सितः इत्यत्र निरवकाशत्वं नास्ति, सावकाशत्वं। यत्र कर्तुरीप्सितमम् इति सूत्रं न प्राप्तं तत्र चारितार्थ्यं वर्तते इति नागेशस्य हृदये काचित् जिज्ञासा, काचित् शङ्का वर्तते। तर्हि कुत्र एतादृशं स्थलं यस्मिन् स्थले सामान्यसूत्रस्य प्रवृत्तिः, तस्मिन् स्थले अपवादसूत्रं चरितार्थं? तदा नागेशः कथयति अग्नौ। अग्नौ इत्याकारकं यदस्थलम्, अग्निः माळवकं वारयति इत्यत्र अग्नौ इत्याकारकं यदस्थलं वर्तते, अग्नौ इत्यत्र एतत् सूत्रं चरितार्थम्। अग्नेः माळवकं वारयति, अग्निः इत्यत्र वारणार्थानाम् ईप्सितं सूत्रं चरितार्थ्यं। तदा भवन्तः विचारयन्तु तत्र सामान्यसूत्रस्य प्रवृत्तिः नास्ति, नो चेत् तदा एतस्य चारितार्थ्यम् अवश्यं भविष्यति। यदि तत्रापि अग्नि इत्यत्रापि कर्तुरीप्सितमं कर्मसूत्रस्य प्राप्तिः अस्ति चेत् तदा एतद् अप्राप्तिस्थले तस्य चारितार्थ्यं नास्ति, एतस्य प्राप्तिरेव तत्र वर्तते। अतः सर्वथा अवच्छेदावच्छेदेन सामान्यसूत्रस्य प्रवृत्तौ सत्याम् एतस्य निरवकाशत्वं भविष्यति। किन्तु नागेशः इदानीं सन्दिहानः प्रश्नम् उपस्थापयितुम् इच्छति, न च अग्नौ तच्चरितार्थम् इति प्रश्नः। अग्नौ इत्यत्र कर्तुरीप्सितमं कर्म इत्यस्य अप्राप्तिः सत्वात् इति पूर्वपक्षः। यतोहि माळवकम् इत्यत्र नागेशः कथयति माळवकम् इत्यत्र कर्तुः ईप्सितमं कर्म इति सूत्रेण सूत्रस्य प्राप्तिः, अग्निः इत्यत्र कर्तुरीप्सितमं कर्म सूत्रस्य अप्राप्तिस्थलम्। एतस्य अप्राप्तिस्थले इदं सूत्रं चरितार्थं कथं श्रीमद्भिः प्रतिपाद्यते यत् इदं सूत्रम् अपवादः स्यात्। अपवादः स एव भवति यस्य सर्वथा अचारितार्थ्यं, तद अप्राप्तियोग्ये अचारितार्थ्यं। तर्हि कर्तुरीप्सितमं कर्म इत्यस्य प्राप्तिस्थले यदि एतस्य चारितार्थ्यं भवेत् तदा एतस्य निरावकाशत्वम्, एतस्य अपवादसूत्रत्वं कथं सम्भवति इति नागेशाभिप्रायः। मन्येऽहं सर्वैर् अवगतम्। मध्ये मध्ये यदा अहं पश्चात् एनं यन्त्रं पश्यामि तदा केचन लिखन्ति अयि गुरुचरणाः, यदि हिंदी भाषयापि मध्ये मध्ये स्यात् तदा अस्मत्कृते महान् आनन्दप्रदं व्याख्यानं भविष्यति इति केषाञ्चित् अभिप्रायो वर्तते। किन्तु किम् अहं करवाणि, यतोहि अत्र भवन्तः न सन्ति, मम समक्षं केवलं यन्त्रं वर्तते, यन्त्रं दृष्ट्वा एव सर्वं कथयामि। तथापि
यत् आवश्यकत्वं यत्र कुत्रचित् आवश्यकता अस्ति तदनुसारम् अहं वदिष्यामि, किन्तु संस्कृतेन यदि भवन्तः सर्वे इदानीम् अवगन्तुं समर्थाः भवन्तु, यदि अवगन्तुं समर्थाः भविष्यन्ति तदैव पारम्परिकशास्त्रस्य संरक्षणं भविष्यति। संस्कृतेन तावत् अवगन्तव्यं, प्रयासः कर्तव्यः। अतएव अहं संस्कृतेन वदामि यद् भवन्तः सर्वे संस्कृतज्ञाः भवन्तु। तर्हि इदानीं प्रश्नः नागेशेन कृतं, यदि कश्चन सन्देहः तर्हि लेख्यं, टिप्पण्यां लेख्यं, यल्लेख्यं यद् अत्र हिन्दीभाषया वक्तव्यम् अहं दृष्ट्वा तत्र कथयिष्यामि। यदि कश्चन न लिखिष्यति तदा अहं केवलं संस्कृतेन वदिष्यामि, संस्कृतम् एव वदिष्यामि। अस्मिन् लाक्डौन् क्रमे एतादृशस्य सङ्कल्पस्य ग्रहणस्य सत्वात् तर्हि न च तच्च अग्नौ चरितार्थं, यतोहि अग्नौ इत्यत्र चारितार्थं वर्तते इति नागेशस्य प्रश्नः। किन्तु अग्रे नागेशः स्वयमेव कथयति कथम् अग्नौ चरितार्थम कथं न चरितार्थम इत्यस्मिन् विषये इदानीं सम्भूय विचारः क्रियते। भवन्तः अपि सन्ति, अहमपि अस्मि। अग्नेः माळवकं वारयति इति नागेशस्य प्रश्नः न च तच्चरितार्थं, वर्णार्थानाम् ईप्सितः सूत्रं चरितार्थम्, उत्तरं ददाति न चरितार्थं। किन्तु प्रश्नः कथम् आगतः, अयं प्रश्नः कथम् आगतः मनसि, यदि न च तच्चरितार्थम् अग्नौ इत्यत्र इदं सूत्रं चरितार्थम् इत्याकारकः प्रश्नः कथम् आगतः। तदा कथयति नागेशस्य हृदि कीदृशः अभिप्रायः वर्तते, कथं भूतः अभिप्रायो वर्तते इदानीं विचिन्तयन्तु। पङ्क्तिं दृष्ट्वा इदानीम् अवलोकयन्तु नागेशः किम् अभिप्रैति। नागेशः कथयति अस्ति वारयिता कश्चन कर्ता, अग्नेः माळवकं वारयति इति कश्चन वारयिता एवं भूतः कर्ता वर्तते यः न इच्छति। किं न इच्छति? अयं माळवकः अग्निं संयुनक्तु इति इच्छा नास्ति। अग्नेः माळवकं वारयति इत्यत्र माळवकः अग्निं संयुनक्तु इत्याकारिका इच्छा कर्तुः न वर्तते। व्यापार विशिष्ट फलाश्रयत्वेन इच्छा न वर्तते यत् अयं माळवकः संयोगवान् अग्नि संयोगवान् भवतु, अग्निं संयुनक्तु इत्याकारिका इच्छा यदि कस्यचित् वारयितुः न वर्तते तदा इच्छोद्देश्यत्वाभावात् अग्नेः कर्मसंज्ञा न प्राप्ता। अतः एतस्य अप्राप्तिस्थले वारणार्थानाम् इत्यस्य चारितार्थ्यम् आगतं। तदा कथम् एतत् सूत्रं प्रति कर्तुः सूत्रं प्रति एतस्य अपवादत्वं कथम् इति नागेशाभिप्रायः। अत्यन्तं गूढतत्त्वेन लिखितम् इदानीं गृह्णन्तु, अत्यन्तं गूढरहस्येन। यतोहि अनेकवारं शेखरग्रन्थः मया तत्र अनुभूतः, शेखरस्य शैली गृहीता, शेखरस्य तात्पर्यं गृहीतं, गुरुचरणैः किं निर्दिष्टमत्र तत्सर्वम् इदानीं योजयित्वा अहं वदामि। पुनः अहं कथयामि कथं तत्सूत्रं चरितार्थम्। अग्नेः माळवकं वारयति इत्यत्र कर्ता माता वर्तते। किं मातुः इच्छा वर्तते यद् अयं माळवकः अग्निं संयुनक्तु। मातृवृत्तिव्यापारजन्य फलाश्रयत्वेन इच्छा वर्तते यदि अयं माळवकः अग्निसंयोगवान् संयोगाश्रयः अग्निः भवतु, तर्हि संयोगाश्रयः अग्निः भवतु, माळवकः अग्निं संयुनक्तु इत्याकारिका इच्छा कस्यचित् तावत् नास्ति, कर्तुः नास्ति। यदि नास्ति तदा ईप्सितं न वर्तते अग्निः, फलाश्रयत्वेन इच्छोद्देश्यता न वर्तते अग्नौ मातुः। मातृवृत्तिव्यापारजन्यं प्रयोज्यं वा यत् फलं तदाश्रयत्वेन इच्छा न वर्तते यत् अयम् अग्निः संयोगवान् भवतु, आहोषित अग्निं संयुनक्तु। एतादृशी इच्छा यदि मातुः न वर्तते तदा ईप्सितमत्वाभावात् फलाश्रयत्वं वर्तते। सुवाचक धातुवाच्यत्व संसर्गेण फलाश्रयः अग्निः वर्तते, किन्तु फलाश्रयत्वेन इच्छोद्देश्यता न वर्तते। अहं यत् कथयामि इदानीं चिन्तयन्तु। फलं किं किमस्ति? उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः। अत्र फलद्वयम्, एकः अभावः, एकः संयोगः। संयोगानुकूल व्यापारः माळवकस्य व्यापारः, तद् अभावानुकूल व्यापारः मातुः व्यापारः। तर्हि मातृवृत्तिव्यापारः प्रधानीभूतव्यापारः। तादृशप्रधानीभूतव्यापारजन्यं व्यापारवाचकधातुवाच्यं किं किं वर्तते? तर्हि व्यापारवाचकधातुवाच्यं फलं संयोगः एवं अभावः। अभावाश्रयः माळवकः, किं संयोगाश्रयः अग्निः वर्तते, किन्तु संयोगाश्रयत्वेन इच्छोद्देश्यता नास्ति। विचारयन्तु। नहि माता इच्छति अयं
संयोगवान अग्निम संजुनक्तु अयं पुत्रः संयोगाश्रयः भवतु अग्निः एतादृशी इच्छा नास्ति। तर्हि स्ववाचक धातुवाच्यस्य फलद्वयस्य सत्त्वेपि माणवकः फलाश्रयत्वेन इच्छोद्देश्यता माणवके माता इच्छति अयं माणवकः मदवृत्ति व्यापारजन्य फलाश्रयः अभावाश्रयो भवतु। तर्हि अभावरूप फलाश्रयत्वेन इच्छोद्देश्यता कुत्र वर्तते माणवके, किन्तु मातृवृत्ति व्यापार वाचक धातुवाच्यं यत् अपरं फलं संयोगः अग्निसंयोगः, तर्हि संयोगाश्रयो भवतु अग्निः एतादृशी इच्छा मातुः न वर्तते। तर्हि धातुपस्थाप्य धातुवाच्य फलाश्रयत्वेपि फलाश्रयत्वेन इच्छोद्देश्यत्वस्य अभावात् अग्नेः कर्मत्वाप्राप्तिः स्थले वारणार्थानाम् ईप्सितः इत्यस्य चारितार्थेन कथम् एतस्य अपवादत्वमिति नागेशस्य हार्दम्। अतएव नागेशः इदानीं न च इति शब्देन प्रश्नं करोति। नागेशः कथयति न च अग्नौ तच्चरितार्थम् एतस्य प्राप्तिस्थले संयोगाश्रयत्वेन इच्छोद्देश्यत्वाभावस्थले अग्नौ इत्यत्र इदं सूत्रं चरितार्थं। तदा कथयति नागेशः सत्यम् अग्निः भवतां मते यदि माता एवम् इच्छति यत् अग्निं संजुनक्तु इत्याकारिका इच्छा मातुः न वर्तते, वारयितुः न वर्तते, तदा फलाश्रयत्वेपि फलाश्रयत्वेन इच्छोद्देश्यत्वाभावात् तत्र अग्निः इत्यत्र कर्मत्वाप्राप्तावपि न एतत् सूत्रं चरितार्थ्यमिति सत्यं, किन्तु इदं वक्तुं शक्यं यद् इदम् अनीप्सितम्। अग्निः अनीप्सितः वर्तते, माणवकः ईप्सितः वर्तते, तर्हि अनीप्सित अर्थले स्थले तथा युक्तं चानीप्सितम् इति चरितार्थं। यदि वारयिता माता वारयित्री इयं माता एवम् इच्छति यत् अग्निः अग्निं संजुनक्तु इत्याकारिका इच्छा मातुः न वर्तते, धातु व्यापारवाचक धातुवाच्य फलाश्रयः अग्निः अस्ति, किन्तु फलाश्रयत्वेन इच्छोद्देश्यभूतः अग्निः नास्ति, तदा सत्यं कर्तुरीप्सित कर्म इत्याकारकस्य सूत्रस्य अप्राप्तावपि तथा युक्तं चानीप्सितं सूत्रे सूत्रस्य अत्र प्राप्तिः। अनीप्सित स्थले तथा युक्तं चानीप्सितम् इदं सूत्रं प्राप्तं। तर्हि ईप्सितं माणवकम् अनीप्सितं वर्तते अग्निः, तर्हि अनीप्सितस्य कर्म संज्ञा तथा युक्तम् इति सूत्रेण प्राप्तम्। ईप्सितस्य कर्म संज्ञा कर्तुः सूत्रेण प्राप्तं। तर्हि ईप्सित अनीप्सित उभयत्र कर्मत्व प्राप्तौ सत्यां वारणार्थानाम् इदं सूत्रं क्व गमिष्यति, तस्मात् निरवकाशः इति नागेशः उत्तरेत्। अत्यन्तं तावत् गूढतत्त्वम् अहं निवेदयामि। यदा कश्चन एवं भूत वारयिता आहोसित वारयित्री माता अग्निं संजुनक्तु इत्याकारिका इच्छा नास्ति, तदा फलाश्रयत्वेपि इच्छोद्देश्यत्वाभावात् अग्नेः कर्मसंज्ञायाः अप्राप्तिः कर्तुः सूत्रेण, किन्तु तदा अनीप्सितत्वात् अनिच्छा विषयत्वात् इच्छा विषयत्वाभावेन तथा युक्तं चानीप्सितं सूत्रेण कर्मत्वं तत्र अग्नेः प्राप्तम्। एतावता एकस्य कर्मसंज्ञा उभयत्र प्राप्तिः, सूत्रद्वयेन कर्मसंज्ञा उभयत्र प्राप्तं, तर्हि निरवकाशत्वं तस्य सूत्रस्य। किन्तु यदि उच्यते भवद्भिः कर्तुरीप्सितमं कर्म इत्यत्र इच्छोद्देश्यत्वं तावद् नाङ्गीकार्यं, केवलं फलाश्रयत्वम् एव ग्राह्यं, धातुपस्थाप्य फलाश्रयत्वं कर्मत्वम् इदमेव लक्षणं वाच्यम्। एतावानेव सूत्रार्थः कर्तव्यः। प्रकृत धातुपात्त प्रधानीभूत व्यापारवाचक धातुपस्थाप्य धातुवाच्य फलाश्रयत्वं कर्मत्वम् इति एतावदुच्यते। पुनः कथयामि लक्षणं सर्वं शेखरे लिखितं। यदि कर्तुरीप्सितमं कर्मित सूत्रे तमपग्रहणं न क्रियते तत्रापि इच्छोद्देश्यत्वं न निवेश्यते, तदा सूत्रार्थो भविष्यति प्रकृत धातुपात्र प्रधानीभूत व्यापारवाचक धातुवाच्य फलाश्रयत्वं कर्मत्वम्। यदि एतावदेव उच्यते इच्छोद्देश्यत्वं न निवेश्यते, तदा काशीं गच्छन् पथि मृतः इत्यत्र कर्म संज्ञा न भविष्यति। काशीं गच्छन् पथि मृतः, तस्य गमनकर्ता देवदत्तः, देवदत्तस्य इच्छा आसीत् काशी गमनं प्रति। काशीम् उद्दिश्य देवदत्तः गच्छन् वर्तते, किन्तु मार्गे मृतः, पथि मृतः, तदा संयोगाश्रयः नास्ति। काशी
देवदत्त वृत्ति व्यापार जन्य यद फलम जन्यम फलम संयोगा तदाश्रय काशी न जाता ये तो ही मार्गे मृता तरी संयोगाश्रय रूप फलाश्रयत्वा भावात् काशीं गच्छन् पथि मृतः इत्यत्र काशी इत्यस्य कर्म संज्ञा न भविष्यति यदि सनर्थः न निवेश्यते अक्ता प्रत्यार्थः तत् अविवक्षितत्वं क्रियते सनर्थस्य अविवक्षा क्रियते केवलं धातु उपस्थाप्य व्यापारवाचक धातु वाच्य फलाश्रयत्वमेव कर्मत्वम् अंगीक्रियते तदा काशीं गच्छन् मार्गे मृतः पथि मृतः इत्याकार के वाक्ये देवदत्तवृत्ति यह व्यापारः तद्वाचका धातुः गम धातुः तद्वाच्यं फलं संयोगः तदाश्रयः काशी न वर्तते किंतु यदि इच्छोद्देश्यतायाः निवेशः क्रियते तदा कर्म संज्ञा भविष्यति इदानीं फलाश्रयत्वाभावेपि संयोगाश्रयत्वाभावेपि संयोगाश्रयत्वेन इच्छा देवदत्तस्य आसीत् यदि देवदत्तः काशीं गच्छन् पथि मृतः तदा देवदत्त वृत्ति व्यापार जन्य फलाश्रयत्वेन देवदत्तस्य इच्छा आसीत् इयं काशी मद्वृत्ति व्यापार जन्य फलाश्रयो भवतु इत्याकारिका देवदत्तस्य इच्छा आसीत् अस्तु नाम मार्गे मृतः सः मार्गे मृतः अस्तु न किन्तु तस्य देवदत्तस्य एतादृशी इच्छा आसीत् इयं काशी मद्वृत्ति गमनजन्य व्यापारजन्य संयोगाश्रयो भवतु काशी एतादृशी इच्छा आसीत् अतः इच्छोद्देश्य भूतायाः कास्याः कर्म संज्ञा भविष्यति इच्छोद्देश्यस्य तत्र उद्देश्यतायाः सत्वात् अतः कर्म संज्ञा भविष्यति अतः इच्छोद्देश्यत्वम् अवश्यं निवेश्यं सूत्रे तस्य अविवक्षितत्वं न करणीयम् यदि इच्छोद्देश्यत्वं निवेश्यते तदा इच्छोद्देश्यत्वस्य सत्वात् कर्म संज्ञा भविष्यति अयं प्रश्नः कदाचित् काश्याम् आगतः आसीत् एतावता तर्हि अवश्यम् इच्छोद्देश्यत्वस्य निवेशः क्रियते यदि निवेशः क्रियते तदा अग्निः तत्र इच्छोद्देश्यता अग्नौ न वर्तते अग्नेः माळवकं वारयति वारयित्री माता एव न इच्छति संयोगवान् अग्निः भवतु एतादृशी इच्छा नास्ति फलाश्रयत्वं वर्तते इच्छोद्देश्यत्वं न वर्तते अतः एतस्य अप्राप्तिस्थले यदि तस्य सूत्रस्य कदाचित् चारितार्थ्यमागमिष्यति तदा अपवादः इदं सूत्रं कथं भविष्यति इति नागेशस्य प्रश्नः सत्यं किन्तु अग्रे नागेशः कथयति तस्यापि इत्यस्य अर्थः अग्निः इत्यस्यापि अग्नेः माणवकं वारयति एतद् घटक यः अग्निः वर्तते तस्यापि धातुपस्थाप्य संयोगरूप फलाश्रयत्वात् इति नागेशस्य पंक्तिः द्रष्टव्यं नागेशः न कथयति यदि कर्तुः ईप्सितमम् इति सूत्रं प्राप्तं तत्र वर्तते सः कथयति तस्यापि अग्नेः इत्यस्यापि धातुपस्थाप्य फलाश्रयत्वात् तर्हि धातुपस्थाप्य फलाश्रयत्वं न कर्तुः सूत्रस्य अर्थः अपि तु धातुपस्थाप्य फलाश्रयत्वं तावत् तथा युक्तं सूत्रस्य अर्थः तर्हि नागेशः कथयति सत्यम् अग्नौ इत्यत्र कर्तुः सूत्रस्य प्राप्तिस्थले एतस्य चारितार्थ्यं प्राप्तं किन्तु तत्रापि धातुपस्थाप्य फलाश्रयत्वेन कर्म संज्ञा तथा युक्तं सूत्रेण प्राप्ता तत्रापि प्राप्ता कर्म संज्ञा अतः कर्म संज्ञायाः सर्वत्र प्राप्तौ सत्यां बाणार्थानां सूत्रस्य अपवादत्वं भविष्यति अचारितार्थ्यं भविष्यति इति नागेशेन उत्तरं दत्तम् अतएव इच्छोद्देश्यत्व घटितस्य वाक्यस्य प्रयोगः नागेशेन न कृतः केवलम् एतावदेव वाक्यं लिखितं नागेशेन यत् तत्रापि तस्यापि तदुपस्थाप्य बारि धातु उपस्थाप्य संयोग रूप फलाश्रयत्वात् कर्मत्वं तस्यापि प्राप्तं लेकिन केन प्राप्तं तदा नागेशेन तत्र इदानीं न किमपि वदति किन्तु नागेशस्य पंक्तिः वदति यत् धातुपस्थाप्य फलाश्रयत्वं लिखितं फलाश्रयत्वेन इच्छोद्देश्यत्वं न लिखितम् एतावता निश्चितं नागेशस्य हृदि आसीत् तथा ईप्सित घटित सूत्रस्य प्राप्तिः नास्ति किन्तु अनीप्सित घटितस्य सूत्रस्य प्राप्तिः अनीप्सित घटिते सूत्रे इच्छोद्देश्यतायाः अनिवेशः तथा युक्तं चानीप्सितम् अनीप्सित पदसन्निधानात् तस्य सूत्रस्य तदीय कर्म संज्ञा उद्देश्यतावच्छेदक कोटौ इच्छोद्देश्यत्वं न भाषते तथा युक्तं चानीप्सितम् इति कर्म संज्ञा विधायकं यत् सूत्रं तदीय सूत्र उद्देश्यत तदीय कर्म संज्ञा उद्देश्यतावच्छेदके इच्छोद्देश्यत्वं न भाषते अनीप्सित पदेन विरोधात् तस्य सूत्रस्य अर्थं तथा युक्तं कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वं केवलम् इच्छोद्देश्यत्वं नास्ति कर्तृवृत्तिः व्यापार विशिष्ट फलाश्रयत्वम् एव तथा युक्तत्वं नाम तद्वत् युक्तत्वं यथा कर्तुः सूत्रेण व्यापारजन्य फलाश्रयत्वस्य कर्म संज्ञा तथैव एतस्यापि सूत्रेण व्यापार विशिष्ट फलाश्रयत्वस्य कर्म संज्ञा तत्सूत्रे इच्छोद्देश्यत्वं भाषते अत्र सूत्रे इच्छोद्देश्यत्वं न भाषते अयमेव भेदः अनीप्सित पदस्य सन्निधानात्
अतः अग्नि इत्यत्र यदि अनीप्सितं तदा अपरेण सूत्रेण कर्म संज्ञा प्राप्ता यदि तावद् कदाचित् एवं भृत्यः कश्चित् वारयिता भृत्यः वर्तते यदा तदा अन्य कर्तुसूत्रेण एव कर्म संज्ञा प्राप्ता भविष्यति तदानीं द्रष्टव्यं लिखितं नास्ति अहं विचिन्त्य वदामि गुरुचरणैः यदुक्तं तद् वदामि। इदानीं यदि कश्चित् भृत्यः अग्नेः माळवकं वारयति इत्यत्र कश्चित् भृत्यः इच्छति माळवकस्य अग्नौ प्रवेशः स्यात् संयोगः स्यात् इच्छति किन्तु स्वामी भयेन वारयति राज्ञः भयेन वारयति माळवकं किन्तु तस्य इच्छा किमस्ति भृत्यस्य एतस्य माळवकस्य प्रवेशः स्यात् अग्नौ अयं प्रविष्टः स्यात् कथं वारयति राजभयादिना यदि राजभयादिना माळवकं भृत्यः वारयति तदा भृत्यस्य एतादृशी इच्छा यत् संयोगवान् भवतु अग्निं संजुनक्तु अयम् अग्निं संजुनक्तु एतादृशी भृत्यस्य इच्छा वर्तते वारणं तु केवल भयेन क्रियते तदा धातु उपस्थाप्य फलाश्रयत्वेन इच्छोद्देश्यतायाः अग्नौ सत्वात् कर्तुः सूत्रेणैव कर्मत्वं प्राप्तं तदा कर्तुः सूत्रेण कर्मत्वम् अग्नेः इत्यस्यापि प्राप्तं माळवक इत्यस्यापि प्राप्तं उभयत्र एकेनैव सूत्रेण सर्वत्र कर्मत्व प्राप्तौ सत्याम् इदं सूत्रं सर्वथा निरवकाशभूतं निरवकाशो विधिः अपवादः अतः तस्य सूत्रस्य बाधं कृत्वा तम सूत्रं बाधयित्वा इदानीम् अवच्छेदावच्छेदेन पादान संज्ञा प्राप्ता भविष्यति सा च न स्यात् अतः तमपग्रहणं कार्यमिति नागेशस्य द्वितीयं तात्पर्यम् एकं तात्पर्यम् एकत्र कर्तुः सूत्रेण कर्म संज्ञा एकत्र अनीप्सितं सूत्रेण कर्म संज्ञा एकन्त यदा वारयित्री माता वर्तते यदि वारयिता कश्चन भृत्यः केवलं वारयति स्वामी भयेन किन्तु इच्छति माळवकस्य प्रवेशः अग्नौ स्यात् मदवृत्ति व्यापारजन्य वारयिता यः भृत्यः तद्वृत्ति व्यापार विशिष्ट फलं संयोगः तादृश अयं संयोगवान् भवतु अग्निः माळवकं प्रति संयोगवान् माळवक निरूपित संयोगवान् भवतु अग्निः इत्याकारिका यदि वारयितुः भृत्यस्य इच्छा वर्तते मनसि केवलं ताडात् भयेन स्वामी भयेन ताड़नादि भयेन भृत्यः एव ने वारणं करोति तदा इच्छोद्देश्यता तस्य वर्तते कर्तुः अतः कर्म संज्ञा तस्य प्राप्ता कर्तुः सूत्रेण उभयत्रापि तदा सर्वथा अपवादभूतमिदं सूत्रं भविष्यति न क्षति इति अपरं समाधानं किन्तु नागेशः इच्छोद्देश्यतायाः तत्र लेखनं न करोति सः कथयति तस्यापि अग्निः इत्यस्यापि धातु उपस्थाप्य संयोग रूप फलाश्रयत्वात् इति लिखति न फलाश्रयत्वेन इच्छोद्देश्यत्वात् इति न लिखति तस्मात् अनीप्सितम् इदम् अयम् अग्निः अनीप्सितः तथा युक्तं सूत्रेण तस्य कर्मत्वं प्राप्तं माळवकस्य कर्मत्वं कर्तुः सूत्रेण प्राप्तं अवच्छेदावच्छेदेन उभयत्र कर्मत्व प्राप्तौ सत्याम् इदं सूत्रं क्व गमिष्यति वारणार्थानाम् अतः अपवादभूतं सूत्रम् अपवादभूतं चेत् तदा सूत्रद्वयं प्रबाध्य उभयोः कर्म अपादान संज्ञा अनेन भविष्यति सा न स्यात् अतः तमपग्रहणं स्यात् तमपग्रहणे कृते विषयभेदः ईप्सितमे इदं सूत्रं चरितार्थं भविष्यति तथा युक्तं तत्र अन्यत्र चरितार्थं भविष्यति एतावता परत्वात् तत्र कर्म संज्ञा तत्र माळवकस्थले बाधिका भविष्यति एवं चाग्नौ इत्यस्य चारितार्थ्यं भविष्यति विषयभेदेन तत्र बाध्यबाधकभावः नास्ति एतत् सर्वं तावद् आगतम् अग्रे नागेशभट्टः कथयति वारयतेश्च बारी धात्वर्थः कः संयोगानुकूल व्यापाराभावानुकूल व्यापारः एष एव प्रवृत्ति विघातः नागेशः कहते थी एष एव उत्तर देश संयोगानुकूल व्यापाराभावानुकूल व्यापारः इसी का नाम प्रवृत्ति विघात है प्रवृत्ति ही उत्तर देश संयोगानुकूल व्यापारः विघातः तदभावानुकूल व्यापारः एवंच ईप्सित शब्दस्य उभयत्रापि कर्तुरीप्सिततमं कर्म इत्यत्रापि ईप्सित शब्दः वारणार्थानां इति सूत्रेपि ईप्सित शब्दः उभयत्रापि क्रिया शब्दः आप धातु घटितः अयं शब्दः यदि क्रिया शब्दः तदा उभयत्रापि तत्र ईप्सितस्य अयमेव अर्थः फला व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वम् ईप्सितत्वम् यदि व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वम् ईप्सितत्वं तर्हि ईप्सितत्वम् उभयत्रापि व्यापार विशिष्टं फलं संयोगः अभावः तर्हि इच्छोद्देश्यत्वेन उभयस्यापि कर्मसंज्ञायाः प्राप्तिः और तत्प्राप्तौ सत्याम् इदं सूत्रम् अपवादभूतम् एतत् सर्वं नागेशेन तावद् विचारितम् अग्रे यदा तमपग्रहणम् आगच्छति तदा कथं विषयभेदः इत्यस्यापि तावद् वर्णनं करोति नागेशः तदा कथयति ईप्सितत्वं किमस्ति ईप्सिततमत्वं किमस्ति ईप्सितत्वं कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वम् ईप्सितत्वं वैशिष्ट्यं च स्ववाचक धातुवाच्यत्वं केवल एकेन संबंधेन ईप्सितत्वं
प्रकृत धातु उपात्त प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वम ईप्सितत्वम वैशिष्ट्यं च स्ववाचक धातुवाच्यत्वम केवलम एकः एव वैशिष्ट नियामकः संबंधः किंतु यदा ईप्सितमत्वं किमस्ति तदा नागेशः कथयति प्रकृत धातु उपात्त प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वं वैशिष्ट्यं च स्ववाचक धातुवाच्यत्व स्वप्रयोज्यत्व इति ईप्सितमत्वं स्वप्रयोज्यत्वं तमपबलात् लभ्यते अतएव वैशिष्ट्यद्वयं यदा भवति तदा ईप्सितमत्वं एकः वैशिष्ट्य नियामकः संबंधः आगच्छति तदा केवलम् ईप्सितः तरी केवल ईप्सित स्थले ईप्सित पदार्थस्य लक्षणं वर्तते प्रकृत धातु उपात्त प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वं केवलं वैशिष्ट्य नियामकः एकः एव सम्बन्धः स्ववाचक धातुवाच्यत्वं किन्तु वैशिष्ट्य नियामकः सम्बन्धद्वयं यदा आगच्छति तदा प्रकृत धातु उपात्त प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वं तत्र वैशिष्ट्यं स्ववाचक धातुवाच्यत्वं स्वप्रयोज्यत्वं उभय सम्बन्धे यत्र उभय सम्बन्धः वैशिष्ट्य नियामकः सम्बन्धद्वयं वर्तते फले व्यापारस्य वैशिष्ट्यं तावत् सम्बन्धद्वयेन वर्तते तत्र ईप्सितमत्वं यत्र फले व्यापारस्य वैशिष्ट्यम् एकेन सम्बन्धेन अस्ति तदा केवलम् ईप्सितत्वम् इति विषयभेदः विषयभेदे वाद्यबाधकभावो न भवति एतत् सर्वं नागेशेन मूले तावद् विचारितं वर्तते एवञ्च पुनः स्वप्रयोज्य विषये नागेशः किमपि वक्तुमिच्छति यदि वैशिष्ट्य नियामकः सम्बन्धः स्वप्रयोज्यत्वरूपः स्वप्रयोज्यत्वं तदा केवलं स्वप्रयोज्यत्वम् एव निवेश्य स्ववाचक धातुवाच्यत्वं यदा न निवेश्यते तदा का क्षतिः इति नागेशः इदानीं विचारयितुम् इच्छति भवन्तः शृण्वन्तु प्रकृत धातु उपात्त आवश्यक कर्तृवृत्ति व्यापार विशिष्ट कर्तृवृत्ति इत्यस्य अर्थः प्रकृत धातु उपात्त प्रधानीभूत व्यापाराश्रयः तदभिन्नः यः आश्रयः तद्वृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वं कर्मत्वं तर्हि किमर्थं स्ववाचक धातुवाच्यत्वं निवेश्यते केवलम् इदमेव वक्तव्यं तमपबलात् स्वप्रयोज्यत्वं स्वप्रयोज्यत्व संबंधेन व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वं कर्मत्वम् इदमेव वक्तव्यं किमर्थं तावद् स्ववाचक धातुवाच्यत्वं निवेश्यते यदि न निवेश्यते तदा भवद्भिरुक्तं यत् कथम मासेषु अश्वं बध्नाति तस्य वारणं जातं तस्य वारणं किमर्थं जातं कर्तृवृत्त प्रकृत धातु उपात्त प्रधानीभूत व्यापाराश्रयः गृहीतव्यः कर्तृपदेन तर्हि प्रकृत धातु बन्ध धातु भक्ष धातु नास्ति यदि अयं सम्बन्धः न दीयते स्ववाचक धातुवाच्यत्वं न निवेश्यते लेकिन कर्तृपदं दीयते कर्तुरीप्सितमम् इत्यत्र कर्तृपदं दीयते कर्तृग्रहणबलात् यतो हि कर्तृग्रहणं व्यर्थं कारकाधिकारादेव क्रियायाः लाभो भविष्यति कर्तृग्रहणं व्यर्थं तर्हि व्यर्थं सत् किं करोति यत् कर्तृपदेन प्रकृत धातु उपात्त प्रधानीभूतः व्यापाराश्रयः गृहीतव्यः प्रकृत धातुपदेन बन्ध धातु तद्धातु उपात्त प्रधानीभूत व्यापाराश्रयः यः दत्तः तद् वृत्ति इच्छा किं वर्तते स्वव्यापारजन्य व्यापार विशिष्ट फलाश्रयत्वेन इच्छा का वर्तते अयम् अश्वः रज्जुशङ्कु संयोगवान् भवतु एतादृशी इच्छा तर्हि मासस्य कर्म संज्ञा स्वयमेव न भविष्यति स्ववाचक धातुवाच्यत्वं किमर्थं निवेश्यते इति नागेशस्य प्रश्नः मूले आगतः अहं मौलातिरिक्तं किमपि न वदामि मौलिकं यदस्ति तदेव वदामि परिष्कारं प्रति नैव गच्छामि अन्यथा एतस्मिन् विषये अनेके परिष्काराः अनेके कल्पाः सन्ति सर्वान् कल्पान् परित्यज्य शेखरकारस्य मौलिकं चिन्तनं किमस्ति तत् अहं ब्रवीमि शेखरकारः कथयति पुनः अहं कथयामि मासेषु अश्वं बध्नाति इत्यस्य वारणं कर्तृग्रहणात् भविष्यति कथं कर्तृग्रहणात् कथं भविष्यति कर्तृपदग्रहण सामर्थ्यात् भविष्यति कथं सामर्थ्यं कारकाधिकारात् व्यापारः लब्धः तर्हि केन आप्तुमिति आकाङ्क्षायां क्रियया आप्तुमिति लाभः कथं भविष्यति तदा प्रकृतौ कारकाधिकारः कारकवृत्तिः यः व्यापारः सा व्यापारः साध्यभूता क्रिया तस्मात् क्रियायाः लाभो भविष्यति क्रियालाभार्थं कर्तृपद यदि न दीयते तदा कर्तृग्रहणं व्यर्थं सत् किं करोति कर्तृग्रहणं तदा कथयति कर्तृपदेन सामान्यः व्यापाराश्रयः न गृहीतव्यः
अपितु प्रकृत धातु उपात्त प्रधानीभूत व्यापाराश्रय गृहीतव्या। देव मासेषु अस्वं बध्नाति इत्यत्र प्रकृत धातु पदेन बन्धेव प्रकृत धातुः बन्ध धातु तद्धातु उपात्त प्रधानीभूत व्यापाराश्रयः यः देवदत्तः तद्वृत्तिः इच्छा व्यापार विशिष्ट फलाश्रयत्वेन इच्छा वर्तते। यद् रज्जुशङ्कु संयोगानुकूल व्यापारः धात्वर्थः मदवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छा अस्ति कर्तुः देवदत्तस्य यद् अयम् अश्वः रज्जुशङ्कु संयोगाश्रयो भवतु। भक्षणाश्रयो गलबिलाद संयोगाश्रयो होती इच्छा नास्ति। कथम प्रकृत धातु उपात्त प्रधानी भक्ष धातु प्रकृत धातु पदेन गृहीतो न भवति, केवलं बन्ध धातु प्रकृत धातु उपात्तेन गृहीतो भवति। तदा अत्र वारणं कर्तृग्रहण बलात् प्रकृत धातु उपात्त प्रधानीभूते तद्ग्रहणेन मासेषु अस्वं बध्नाति इत्यस्य वारणं भवति। स्ववाचक धातुवाच्यत्वं किमर्थं निवेश्यते? केवलं स्वप्रयोज्यत्वं निवेश्यताम्। स्वप्रयोज्यत्वस्य फलम् अग्नेः माळवकं वारयति ज्ञातम्। एवञ्च यदि स्ववाचक धातुवाच्यत्वं न निवेश्यते तदा नागेशः कथयति मासेषु अस्वं बध्नाति इत्यत्र दोषः अस्ति। कथं? यदि कर्तृग्रहण सामर्थ्यात् प्रकृत धातु पात्तः बन्धः बन्ध धातु वृत्ति बन्ध धातु वाच्यः व्यापाराश्रयः कर्ता गृह्यता प्रकृत धातु पदेन बन्ध धातु गृह्यता तत्रापि दोषः मासेषु अस्वं बध्नाति इत्यत्र। यदि कर्तृग्रहण सामर्थ्यात् प्रकृत धातुः बन्ध धातुः एव अङ्गीक्रियते तत्रापि दोषः। कथम्? इदानीं कथयामि। यः अस्वं बध्नाति चैत्रः तस्य एतत् तात्पर्यं पुष्ट्यर्थं बध्नाति। मासनासः न स्यात् एतदर्थं न बध्नाति, अन्यत्र न बध्नाति, अपितु मासक्षेत्रे पुष्ट्यर्थं बध्नाति। यदा अयं अश्वः मासभक्षणेन पुष्टो भवेत् इति धिया मासक्षेत्रे अस्वं बध्नाति इति तात्पर्येण कश्चित् वदति मासेषु अस्वं बध्नाति तदा प्रकृत धातु उपात्तः धातुः कः? बन्ध धातुः। तद्धातु उपात्त प्रधानीभूत व्यापाराश्रयः कः? व्यापाराश्रयः चैत्रः। तद्वृत्तिः व्यापार रज्जु शंकु संयोगानुकूल व्यापार विशिष्टं फलं वैशिष्ट्येन केवल एकः सम्बन्धः निवेश्यते स्वप्रयोज्यत्व रूपः स्ववाचक धातुवाच्यत्वं न निवेश्यते। अतः व्यापारः रज्जु शंकु संयोगानुकूल व्यापारः व्यापार प्रयोज्यं फलं यथा रज्जु शंकु संयोगः तदा भक्षणमपि गलबिलाद संयोगोपि। कथं? बन्धन प्रयोज्यं भक्षणमपि वर्तते। किमर्थं बध्नाति? भक्षणाय बध्नाति। अतः बन्धनस्य प्रयोज्यं वर्तते भक्षणम्। अतः भक्षणाश्रयस्य मासस्य पुनः कर्म संज्ञा भविष्यति कर्तृपदेन प्रकृत धातु उपात्तस्य ग्रहणेपि। यदि स्ववाचक धातुवाच्यत्वं न निवेश्यते कर्तृग्रहण सामर्थ्यात् प्रकृत धातु उपात्तः एव प्रकृत धातु उपात्त धातुः गृह्यते, बन्ध धातुः गृह्यते। बन्ध धातु उपस्थाप्यः यः प्रधानीभूत व्यापारः तादृश व्यापार प्रयोज्यं फलं यथा रज्जु शंकु संयोगः तथैव गलबिलाद संयोगोपि भक्षणमपि वर्तते प्रयोज्यं। क्यों? यतो हि पुष्ट्यर्थं बध्नाति। अतः भक्षणाश्रयस्य मासस्य पुनः कर्मत्वापत्तिः तत्र कर्मत्वं न स्यात्। तदर्थं वैशिष्ट्य नियामके संसर्गे न केवलं स्वप्रयोज्यत्वं देयम् अपितु स्ववाचक धातुवाच्यत्वं वैशिष्ट्य नियामक संबन्धः अयमपि संबन्धः तत्र देयः इति नागेशस्य हार्तम्। अतएव नागेशः कथयति इदानीं मूले यदा अहं नागेश पंक्तिं पठामि शृण्वन्तु भवन्तः। यदा पुष्ट्यर्थं अक्षरशः पठामि यदा पुष्ट्यर्थं मासभक्षणाय मासक्षेत्रे अश्वबन्धनं तदा मासेषु अस्वं बध्नाति इत्यत्र मासानां कर्मत्वं प्राप्तं बन्धन प्रयोज्य भक्षण रूप फलाश्रयत्वात्। बन्धन व्यापार प्रयोज्य भक्षणस्यापि फलाश्रयत्वात् प्राप्तं किंतु इदानीं न स्यात्। अतः स्ववाचक धातुवाच्यत्वं निवेश्यं फले अपि स्ववाच्यत्वं निवेश्यं। यस्य व्यापार यद्वृत्ति व्यापारस्य वाचकः धातुः तद् धातुवाच्यं फलं ग्राह्यम्। यदि बंधन धातु उपात्त व्यापारस्य आश्रयः कर्ता तदा बंध धातु वाच्यं फलं ग्राह्यं तर्हि भक्षणं बंध धातु वाच्यं नास्ति। अतएव मासस्य कर्म संज्ञा न भवति। अतः स्ववाचक धातुवाच्यत्वम् इति निवेश्यं। केवलं मासेषु प्रसक्तः अश्वः प्रसक्तम् अश्वम् अन्यत्र बध्नाति मासनासो मा भूत् तदर्थ अन्यत्र बध्नाति
कर्मणा ईप्सिता मासा न तु कर्तुः यदि एतद्धिया मासेषु अस्वं बध्नाति उदाह्रियते तदा कर्तृग्रहण सामर्थ्यात् प्रकृत धातुपात्तः व्यापारः बंध धातुरेव गृह्यते बंध धातुपात्त व्यापार वृत्ति व्यापार प्रयोज्यं फलं भक्षणं भक्षणाश्रयस्य मासस्य पुनरपि कर्तृत्वापत्तिः कर्मत्वापत्तिः सा च आपत्तिः न स्यात् तदर्थम् इदानीं कर्तृग्रहण बलात् द्वितीयः प्रथमः सम्बन्धः स्ववाचक धातुवाच्यत्वम् अवश्यं तावत् अयं सम्बन्धः निवेश्यः वैशिष्ट्येषु इति मया निरूपितम्। इदानीं पुनः अहम् एकं हार्दिकं तत्त्वम् उपस्थापयामि, सावधानेन सर्वे शृण्वन्तु। नागेशः कथयति सत्यं पुष्ट्यर्थं यदा बध्नाति तदा बन्धनं तावत् भक्षणस्य प्रयोजकं वर्तते, भक्षणं तावत् बन्धनप्रयोज्यं वर्तते। अतः बंधन प्रयोज्य भक्षणाश्रयस्य मासस्य कर्मत्वं प्राप्तम्। अतः कर्तृग्रहणं पुनरपि व्यर्थं तत्सामर्थ्य स्ववाचक धातुवाच्यत्वं यद् व्यापारवाचको धातुः तदेव वाच्यं फलं ग्राह्यम् इति दिया भक्षणं बन्धनं वाच्यं नास्ति। अतः फलाश्रयस्य मासस्य कर्म संज्ञा न भवति, सर्वं सत्यं। किन्तु स्वप्रयोज्यत्व इत्यस्य स्थाने लाघवात् जन्यत्व स्वजन्यत्वं निवेशनीयम्। मया उक्तं प्रयोज्यता कुत्र भवति? जन्येपि जन्येपि जन्यत्व एतदुभय साधारणं तावत् प्रयोज्यत्वं भवति। जन्यम् उभय साधारणं प्रयोज्यं। तर्हि उभय साधारण स्वप्रयोज्यत्वम् अनिवेश्य स्वजन्यत्वं निवेशनीयम् इति नागेशः इच्छति। नागेशः कथयति प्रयोज्यत्वं कथं निवेश्यते, जन्यत्वं निवेश्यताम्। अतएव शेखरग्रन्थे लिखति पश्यन्तु भवन्तः प्रयोज्यत्व निवेशात् इति नागेशस्य पंक्ति। प्रयोज्यत्व निवेशात् इति कथने नागेशः किमिच्छति? प्रयोज्यत्व निवेशात् किमपि अतिरिक्तं फलम् आगच्छति। यदि प्रयोज्यत्वं न निवेश्यते, प्रयोज्यत्वस्य स्थाने जन्यत्वं निवेश्यते, तदा सूत्रार्थः कः भविष्यति? प्रकृत धातुपात्त प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यं यत् तत्कारकं तत्कर्म संज्ञकं वैशिष्ट्यं च स्ववाचक धातुवाच्यत्व स्वजन्यत्व। प्रयोज्यत्वं न निविष्टं, स्वजन्यत्वं। तर्हि स्वजन्यत्वं निवेश्यते तदा कुत्रचित् दोषः नास्ति। यथा देवदत्तः कटं करोति, प्रकृत धातुपात्त प्रधानीभूत व्यापारः क्री धातुपस्थाप्य व्यापाराश्रयः कर्ता चैत्रः देवदत्तः तद्वृत्ति इच्छा व्यापार विशिष्ट फलाश्रयः व्यापार विशिष्टं फलम् उत्पत्तिः उत्पत्त्याश्रयः यङ्कटः भवति इत्याकारी का इच्छा। वैशिष्ट्यं च स्ववाचक धातुवाच्यत्व उत्पत्तौ व्यापारवाचक धातुवाच्यत्वं गच्छति। जन्यत्वं स्वं व्यापारः तज्जन्यत्वं व्यापारजन्या उत्पत्तिः। अतः स्वजन्यत्वमपि उत्पत्तौ गतं, स्ववाचक धातुवाच्यत्वमपि उत्पत्तौ गतं। अतः उत्पत्त्याश्रयत्वेन इच्छोद्देश्यस्य कटस्य कर्मसंज्ञा भविष्यति। कटं करोति चैत्रः इति सिद्धं। किमर्थं स्वप्रयोज्यत्वं निवेश्यति इति नागेशभट्टस्य अभिप्रायः। यदि स्वप्रयोज्यत्वस्य स्थाने स्वजन्यत्वं निवेश्यते तदा नागेशः कथयति गां दोग्धिपयः इत्यस्य पयसः कर्म संज्ञा न भविष्यति। यदि जन्यत्वं निवेश्यते तदा गां दोग्धिपयः इत्यत्र विभागानुकूल व्यापारानुकूल व्यापारार्थक दुहि योगे पयसः कर्म संज्ञा न स्यात् इति अस्पष्टं भाष्ये इति नागेशः कथयति। नागेशस्य वाक्यम् अहं पठामि। प्रयोज्यत्व निवेशात् फलं प्रतिपादित अर्थात प्रयोज्यत्व स्थाने स्वजन्यत्वं यदा निवेश्यते तदा गां दोग्धिपयः इत्यादौ विभागानुकूल व्यापारार्थक दुधातु प्रयोगे पयसः कर्मत्व असिद्धिः। अतः प्रयोज्यत्वं निवेश्यं जेन पयसः कर्मत्व सिद्धिरिति भाष्ये। इदानीम् अहं संघटयामि, शृण्वन्तु। स्वजन्यत्व निवेशे गां दोग्धिपयः इत्यत्र पयसः कर्मत्वस्य प्राप्तिः कथं नास्ति। इदानीं कथयामि। दूधात्वर्थः कः? गां दोग्धि तत्र दूधातु प्रकृत धातु तस्य अर्थः कः? विभागानुकूल व्यापारानुकूल व्यापारः। विभागानुकूल व्यापारः कस्य व्यापारः? गोवृत्ति व्यापारः। गां दोग्धिपया गोपवृत्ति व्यापारः अंतिम व्यापारः। गोवृत्ति व्यापारः विभागानुकूल व्यापारः। गौः पयस्त्यजति गोपः त्याजयति। त्यजनोपसर्जनं त्याजनं दूधात्वर्थः। त्यजनोपसर्जनं त्यजनं विभागानुकूल व्यापार तद विशिष्टं त्याजनं तदनुकूल व्यापार। अतः विभागानुकूल व्यापारानुकूल व्यापारः दूधात्वर्थः। तर्हि अत्र गोपः गांदोग्धिपयः इत्यत्र गोपवृत्ति व्यापारः प्रधानीभूतः अंतिम व्यापारः। तादृश व्यापार विशिष्टं फलं विभागः अस्ति न वा? वैशिष्ट्यंच स्ववाचक धातु वाच्यत्वं स्वं व्यापारः तद्वाचको धातु दुधातु तद्वाच्यं विभागे गच्छति। दुधातु वाच्यं फलं विभागः वर्तते। एकः सम्बन्धः गतः। द्वितीयः सम्बन्धः प्रयोज्यत्वं न निवेश्यते स्वजन्यत्वं। तर्हि गोपवृत्ति व्यापार जन्यः विभागः वर्तते।
न वर्तते। गोवृत्ति व्यापारजन्य विभागस्तु गोवृत्ति व्यापारजन्य न अंतिम व्यापारजन्य, अतः स्वजन्यत्वं विभागे न गतम्। अतः वैशिष्ट्य नियामकः एकः संबन्धः गतः एकः न गतः, एक सत्त्वेपि द्वयं नास्ति, अतः विभागः व्यापारे विशिष्टं फलं नास्ति। अतः फलाश्रयत्वेन इच्छोद्देश्यभूतस्य पैसा कर्म संज्ञा न भविष्यति। गां दोग्धिपयः इति प्रयोगस्य असंगतिः अकहितञ्च सूत्रस्य खण्डनावसरे। अकहितञ्च सूत्रं यदा नास्ति दुधातुः व्यापारद्वयार्थकः तस्मिन् तदा कर्तुः सूत्रेण गतार्थं भवति, तदा कर्म संज्ञा पैसः न भविष्यति। अकथितञ्च सूत्रस्य अभावे अयं विचारः। यदा अकथितञ्च सूत्रं भाष्ये प्रत्याख्यातं कर्तुः सूत्रेण सर्वत्र गतार्थं गो इत्यस्यापि कर्म संज्ञा कर्तुः सूत्रेण पैसः अपि कर्म संज्ञा कर्तुः सूत्रेण, किन्तु प्रयोज्यत्व निवेशाभावे न भविष्यति। यतो हि गोपवृत्ति व्यापारजन्यः विभागो नास्ति। गोपवृत्ति व्यापारजन्यस्तु व्यापार गोवृत्ति व्यापार जन्य विभाग न गोपवृत्ति व्यापार जन्य, अतः प्रयोज्यत्वं निवेश्यम। प्रयोज्यत्व निवेशे प्रयोज्यत्वं नाम जन्यजन्यत्वं, तर्हि गोपवृत्ति व्यापार जन्य विभाग, गोपवृत्ति व्यापार जन्य गोवृत्ति व्यापार जन्य विभाग, अतः गोपवृत्ति व्यापार जन्य विभाग, गोपवृत्ति व्यापार जन्य गोवृत्ति व्यापार तद्जन्य विभाग, अतः गोपवृत्ति व्यापार जन्य विभाग, अतः विभागे स्वप्रयोज्यत्वं गतम्। अतः व्यापार वैशिष्ट नियामकः सम्बन्धः एतावता उभय संबंधेन व्यापार विशिष्टं फलं विभागः फलाश्रयत्वेन इच्छोद्देश्यस्य पैसः कर्म संज्ञा भविष्यति प्रयोज्यत्व निवेशात् न क्षतिः इति एतावत्पर्यन्तं नागेशभट्टेन विचारितम्। इदानीम् अत्र कर्तुः सूत्रस्य सर्वथा प्रयोजनमागतं। स्ववाचक धातुवाच्यत्वं न निवेश्यते तदा पुष्ट्यर्थं यदा बध्नाति तदा दोषः। तमपग्रहणस्य प्रयोजनमागतम्। अग्नेः माणवकं वारयति यदा कश्चित् भृत्यः एवं इच्छति अग्निसंयोगः तदा एकेनैव सूत्रेण कर्मसंज्ञा प्राप्ति अपवादभूतं तत्सूत्रम् एतत् सर्वं मया विचारितम्। एवञ्च तमपग्रहण विचारानन्तरं स्वप्रयोज्यत्वस्य स्थाने स्वजन्यत्वं निवेश्यम् इत्यस्यापि प्रयोजनम् अस्माभिः निरूपितं गामदोग्धिपया। इदानीं कर्मग्रहणस्य किं प्रयोजनं? कर्तुरीप्सितमं कर्मिति सूत्रे कर्मग्रहणस्य किं प्रयोजनम् अल्पीयसाकालेन इदानीं निरूप्य समापयिष्यामि। भवन्तः सावधानेन शृण्वन्तु, यतोहि इदानीं पंचदिनानि व्यतीतानि षड्दिनानि इदानीं व्यतीतानि कर्तुः सूत्रस्य व्याख्याने, अतः अत्रैव समाप्तं सूत्रं व्याख्यानं समाप्तं स्यात् इति अहम् इच्छामि। अतः केवलम् अल्पीयसाकालेन अल्पं वदिष्यामि। कर्तुरीप्सितमं कर्मसूत्रे कर्मग्रहणं किमर्थम् इति प्रश्नः। भवन्तः सर्वे सिद्धान्तकौमुदीमपि पठन्ति स्म, पठन्ति च पठिष्यन्ति च। तर्हि सिद्धान्तकौमुद्यां किमुक्तं? कर्मग्रहण विचार यथा कर्तुः किं मासे स्वस्वं बध्नाति, तमपग्रहणं किं पैसाओदनं भुङ्क्ते, कर्मग्रहणं किमर्थं? तदा दीक्षितः कथयति कर्म अदिशिंगस्थासां कर्मित सूत्रात् कर्मग्रहणानुवृत्ति कर्मग्रहणस्य लाभो भविष्यति। कर्मग्रहणम् आधार निवृत्त्यर्थं तेन अन्यथा गेहं प्रविशति इत्यत्रैव स्यात्, हरिं भजति इत्यत्र न स्यात्, तण्डुलं पचति इत्यत्र न स्यात् इति मूल सिद्धान्ते मूल वाक्ये एवम् आगतम्। अस्य वाक्यस्य विवरणं क्रियते। सिद्धांत कौमुद्याः यत्किमपि तात्पर्यं तद् अहं कथयामि। अदिशिंगस्थासां कर्म अष्टाध्याय्यां कर्तुः सूत्रात् पूर्वं वर्तते। अदिशिंगस्थासां कर्मिति सूत्रात् पूर्वम् आधारोऽधिकरणं वर्तते। अष्टाध्याय्यां कीदृशः क्रमः तत्क्रमम् अहं कथयामि। प्रथमम् आधारोऽधिकरणं, तदनन्तरम् अदिशिंगस्थासां कर्म, तदनन्तरम् उपानबध्याङ्गवशः अभिनिविशश्च एवञ्च तदनन्तरं कर्तुरीप्सितमं कर्म। तर्हि कर्म शब्दस्य अनुवृत्तिः क्रमशः आगच्छति। सर्वप्रथमम् एकत्र कर्मग्रहणमासीत् अदिशिंगस्थासां कर्म। अस्मिन् सूत्रे आधारस्य अनुवृत्तिः आगच्छति, यतोहि एतत् सूत्रात् पूर्वं सूत्रं वर्तते अदिशिंग आधारोऽधिकरणं। तर्हि आधारोऽधिकरणम् इति सूत्रात् आधारपदस्य अनुवृत्तिः अदिशिंगस्थासां कर्म इति सूत्रे आगच्छति। तस्मात् अदिशिंगस्थासां कर्मसूत्रस्य अर्थः येषाम् आधारः कर्मसंज्ञकः स्यात्। येषां केषाम्? अधिपूर्वाणाम् येषां सिंह अस्था अदिशिंग अस अस्था एतेषाम् अधिपूर्वाणाम् एतेषां धातूनां यः आधारः सः कर्मसंज्ञः वैकुण्ठम् अध्यासते, वैकुण्ठम् अधिसेते, वैकुण्ठम् अध्यास्ते एवं उदाहरणानि। तर्हि वैकुण्ठस्य आधारस्य कर्म आधारोऽधिकरणं सूत्रेण अधिकरणसंज्ञा प्राप्ता आसीत्, किन्तु अदिशिंगस्थासां सर्वमिदं विशेषभूतं सूत्रम् आधार अधिकरणसंज्ञां बाधित्वा तत्र कर्मसंज्ञा क्रियते। एतावता वैकुण्ठम् अधितिष्ठति, वैकुण्ठम् अधिसेते, वैकुण्ठम् अध्यास्ते इति रूपं सिद्ध्यति। तदनन्तरम् अभिनिविशश्च एतेषाम् आधारः कर्मसंज्ञकः। तत्रापि
उपान अध्यांगवशः तत्रापि उप अनु अधि एतेषाम् उपसर्गपूर्वकाणां धातूनां यः आधारः सा कर्मसंज्ञकः। तर्हि आधारस्य अनुवृत्तिः क्रमेण गच्छति। अधिसिंहस्थासां कर्मसूत्रे आगच्छति, तदनन्तरम् अग्निविशेषसूत्रे आधारः अपि आगच्छति, कर्म अपि आगच्छति। तदनन्तरम् उपानो अध्यांगवशः इति सूत्रेपि वस्तेराधारः कर्मसंज्ञकः स्यात्, तर्हि तत्रापि आधारः कर्मसंज्ञा इति पदद्वयस्य अनुवृत्तिः। तदनन्तरं कर्तुरीप्सितमं कर्म इति सूत्रं वर्तते। अस्मिन् सूत्रेति कर्मग्रहणं न क्रियते, तथा यथा एतस्मात् सूत्रात् सूत्रद्वये आधारः कर्म पदद्वयम् अनुवृत्तं भवति, तदा अस्मिन्नपि सूत्रे आधार कर्म इति पदद्वयम् अनुवृत्तं भविष्यति। यथा पूर्वमासीत् उपानवत् अध्यांगवशः अभिनिविशश्च इति सूत्रद्वये आधारस्यापि निवृत्तिः कर्मपदस्यापि निवृत्तिः, तर्हि एतत् सूत्रद्वयानन्तरं कर्तुरीप्सितमं कर्म यत् सूत्रं तस्मिन् सूत्रेपि आधारस्य निवृत्तिः कर्मपदस्य निवृत्तिः आगमिष्यति। तर्हि यदि आधारपदमपि आगतं कर्मपदमपि आगतं तदा का क्षतिः आगच्छतु, किन्तु एतत् सूत्रे कर्तुरीप्सितमं कर्मसूत्रे कर्मग्रहणं न कार्यं। पूर्वसूत्रात् कर्मपदस्य निवृत्तिः आधारपदस्यापि अनुवृत्तिः आगमिष्यति, आगच्छतु का क्षतिः। तदा कथयति यदि केवलम आधारः आगमिष्यति तदा ईप्सित तम पदार्थ भिन्नः कश्चित् आधारः। यः आधारः ईप्सितमः अवाधारूपी तस्य आधारस्य कर्मसंज्ञा भविष्यति। यः केवलम ईप्सितमः नैव आधारः तस्य कर्मसंज्ञा न भविष्यति। यथा तण्डुलं पचति केवलम ईप्सितमः फलाश्रयत्वेन इच्छोद्देश्यता वर्तते तण्डुले, तर्हि तण्डुलः विक्लित्तेः आश्रयः किन्तु आधारः नास्ति। आधारोनाम कर्तृकर्मद्वारा क्रियायाः आधारः, आधारपदं कर्तृकर्मद्वारा क्रियाश्रये रूढः आधारपदं, न केवलं कस्यचित् पदार्थस्य कस्यचित् वस्तुनः आश्रयः आधारः इति आधारपदस्य अर्थः नास्ति। आधारपदं व्याकरणशास्त्रे पारिभाषिकं किं नाम आधारः, कर्तृकर्मद्वारा क्रियायाः आश्रयः आधारः इति आधारस्य परिभाषा वर्तते। मन्येऽहम् अत्रैव संक्षेपं करोमि, पुनः एतस्मिन् विषये कथयिष्यामि। बहु तावत् वक्तव्यमस्ति, यतोहि समन्वयः कर्तव्यः। ईप्सितमपि वर्तते, आधारः अपि आगमिष्यति, उभयोः तावत् समन्वयः कथं करणीयः एतत् सर्वं श्वः अहं वदिष्यामि। अहम् अत्रैव विरमामि। सर्वान् नमस्करोमि, धन्यवादाः। पुनः भवन्तः आगच्छन्तु इति अहं प्रार्थयामि। अत्रैव समापयामि। धन्यवादाः।